ओम श्री महामृत्युंजय स्तोत्रम् विनियोगः। ओम अस्य श्री महामृत्युंजय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप्छन्दः श्री मृत्युंजयो देवता गौरी शक्तिः समस्तवृत्तो उपशमनार्थं सकल ऐश्वर्य प्राप्त्यर्थं जपे विनियोगः। ध्यानम्। ओम चैतन्यं सुमनं मनं मनमनं मानं मनं वामनं विश्वसारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं कैलासाधिपतिं भवं भवभवं भावं भवं माधवम्। अथ मृत्युंजय स्तोत्रम्। ओम रुद्रं पशुपतिं स्त्राणुं नीलकण्ठं उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरोवाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अच्छमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरोपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अल्पायुर्देहि मे नित्यं यावदायुर्योगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अथ माहात्म्य। मार्कण्डे कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्योः भयं नास्ति चाग्निचोरभयं क्वचित्। सदावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जया महादेव त्राहि मां शरणागतं जन्ममृत्यो जरारोगैः पीडितं कर्मबन्धनैः। तावकस्त्वगतः प्राणः त्वच्चितोऽहं सदा मृडा इति विज्ञापदेवेशं त्र्यम्बकाख्याममुं जपेत्। नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः। ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरोपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं बृहद्ध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामुकुटं धारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
आनन्दं परमं नित्यं कैवल्यवददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थिते कर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरोवाक्षं चन्द्रार्धकृतशेखरां नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे नित्यं यावदायुरारोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थिते संहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्मा मार्कण्डे कृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्यो भयं नास्ति चाग्निचोरभयं क्वचित् सदा वृत्तं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने तावकस्त्वागतप्राणः त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्बलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवी संमृगभध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति रक्षं चतुर्भुजं शान्तं जडामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यवददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थिते कर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे नित्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थिते संहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्म्या मार्कण्डे कृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्यो भयं नास्ति चाग्निचोरभयं क्वचित् सदावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने तावकस्त्वागतप्राणा त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति
त्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अच्छमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अल्पायुर्देहि मे नित्यं यावदायुर्विरोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्म्य मार्कण्डे कृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्योर्भयं नास्ति चाग्निचोरभयं क्वचित् सदावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जया महादेव त्राहि मां शरणागतं जन्ममृत्यो जरारोगैः पीडितं कर्मबन्धने तावकस्त्वगतप्राणः त्वच्चितोऽहं सदा मृडा इति विज्ञापदेवेशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं बृहद्ध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्रक्षं चतुर्भुजं शान्तं जटामुकुटं धारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यवददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे नित्यं यावदायुरारोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्म्य मार्कण्डे कृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्योर्भयं नास्ति चाग्निचोरभयं क्वचित् सदावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्यो जरारोगैः पीडितं कर्मबन्धने तावकस्त्वागतप्राणः त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः
ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि सरसा देवं किं नो मृत्युः करिष्यते कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि सरसा देवं किं नो मृत्युः करिष्यते नीलकण्ठं विरूपाक्षं निर्बलं निरुपद्रवं नमामि सरसा देवं किं नो मृत्युः करिष्यते वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि सरसा देवं किं नो मृत्युः करिष्यते देवदेवं जगन्नाथं देवी संमृगवध्वजा नमामि सरसा देवं किं नो मृत्युः करिष्यते त्रक्षं चतुर्भुजं शान्तं जडामुकुटधारिणं नमामि सरसा देवं किं नो मृत्युः करिष्यते भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि सरसा देवं किं नो मृत्युः करिष्यते अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि सरसा देवं किं नो मृत्युः करिष्यते आनन्दं परमं नित्यं कैवल्यवददायिनीं नमामि सरसा देवं किं नो मृत्युः करिष्यते अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि सरसा देवं किं नो मृत्युः करिष्यते प्रलयस्थिते कर्तारम् आदिकर्तारमीश्वरं नमामि सरसा देवं किं नो मृत्युः करिष्यते व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि सरसा देवं किं नो मृत्युः करिष्यते गंगाधरं शशिधरं शङ्करं शूलपाणिनीं नमामि सरसा देवं किं नो मृत्युः करिष्यते स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि सरसा देवं किं नो मृत्युः करिष्यते कल्पायुर्देहि मे नित्यं यावदायुर्रोगतां नमामि सरसा देवं किं नो मृत्युः करिष्यते शिवेशानं महादेवं वामदेवं सदाशिवं नमामि सरसा देवं किं नो मृत्युः करिष्यते उदपत्तिस्थिते संहारकर्तारम् ईश्वरं गुरुं नमामि सरसा देवं किं नो मृत्युः करिष्यते अथ माहात्म्या मार्कण्डे कृतं स्तोत्रं यावडिच्छिवसन्निधौ तस्य मृत्युभयं नास्ति चाग्निचोरभयं क्वचित् सदाव्रतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेति स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जया महादेवा त्राहि मां शरणागतं जन्ममृत्यो जरारोगैः पीडितं कर्मबन्धने तावकस्त्वागतप्राणात् त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवीशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं पशुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि सरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि सरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि सरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि सरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवी संवृषभध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अच्छमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अल्पायुर्देहि मे नित्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थिति संहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्म्य मार्कण्डे कृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति चा
चाग्निचोरभयं क्वचित् सदावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने तावकस्त्वगतः प्राणः त्वच्चितोऽहं सदा मृडा इति विज्ञापदेवेशं त्र्यम्बकाख्यममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं बृहद्ध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्रक्षं चतुर्भुजं शान्तं जटामुकुटं धारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यवददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थिते कर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरां नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे नित्यं यावदायुरारोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थिते संहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्मा मार्कण्डे कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्यो भयं नास्ति चाग्निचोरभयं क्वचित् सदा वृत्तं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने तावकस्त्वागतः प्राणः त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं बृहद्ध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यवददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थिते कर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति
स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे नित्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उदपत्तिस्थिते संहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्म्या मार्कण्डे कृतं स्तोत्रं यावडिच्छिवसन्निधौ तस्य मृत्यो भयं नास्ति चाग्निचोर भयं क्वचित् सदाव्रतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जया महादेवा त्राहि मां शरणागतं जन्ममृत्यो जरारोगैः पीडितं कर्मबन्धनैः तावकस्त्वागतप्राणात् त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवीशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं पशुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरोवाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अच्छमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरोपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्त्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अल्पायुर्देहि मे नित्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थिति संहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्म्या मार्कण्डे कृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्यो भयं नास्ति चाग्निचोर भयं क्वचित् सदाव्रतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जया महादेवा त्राहि मां शरणागतं जन्ममृत्यो जरारोगैः पीडितं कर्मबन्धनैः तावकस्त्वगतप्राणः त्वच्चितोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरोपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति
देवदेवं जगन्नाथं देवी संबृहद्ध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्रक्षं चतुर्भुजं शान्तं जदा मुकुटं धारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यवददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थिते कर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरोवाक्षं चन्द्रार्धकृतशेखरां नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे नित्यं यावदायुरारोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थिते संहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्मा मार्कण्डे कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्यो भयं नास्ति चाग्निचोरभयं क्वचित् सदा वृत्तं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने तावकस्त्वागतप्राणः त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ॐ रुद्रं वसुपतिं स्त्राणुं नीलकण्ठम् उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कालमूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्बलं निरुपद्रवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवी संबृहद्ध्वजा नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्रक्षं चतुर्भुजं शान्तं जडामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यवददायिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणवल्लभां नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थिते कर्तारम् आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनीं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे नित्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थिते संहारकर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अथ माहात्म्या मार्कण्डे कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्यो भयं नास्ति चाग्निचोरभयं क्वचित् सदावृतं प्रकीर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धने तावकस्त्वागतप्राणात् त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्याममुं जपेत् नमः शिवाय साम्बाय हरे परमात्मने प्रणतक्लेशनाशाय योगिनां पदये नमः योगिनां पदये नमः ओम इति मार्कण्डे कृतं महामृत्युञ्जयस्तोत्रं सम्पूर्णम्। ओम श्री महामृत्युञ्जयाय नमः।